श्रीसुब्रह्मण्यसहस्रनामस्तोत्रम्। ऋषय ऊचुः। सर्वशास्त्रार्थतत्त्वज्ञ सर्वलोकोपकारक वयं चातिथयः प्राप्ता आतिथेयोऽसि सुव्रत। ज्ञानदानेन संसारसागरात्तारयस्व नः। कलौ कलुषचित्ता ये नराः पापरताः सदा। केन स्तोत्रेण मुच्यन्ते सर्वपातकबन्धनात्। इष्टसिद्धिकरं पुण्यं दुःखदारिद्र्यनाशनं सर्वरोगहरं स्तोत्रं सूतनो वक्तुमर्हसि। श्रीसूत उवाच। शृणुध्वं ऋषयः सर्वे नैमिषारण्यवासिनः। तत्त्वज्ञानतपोनिष्ठाः सर्वशास्त्रविशारदाः। स्वयंभुवा पुरा प्रोक्तं नारदाय महात्मने। तदहं सम्प्रवक्ष्यामि श्रोतुं कौतूहलं यदि। ऋषय ऊचुः। किमाह भगवान् ब्रह्मा नारदाय महात्मने। सूतपुत्र महाभाग वक्तुमर्हसि साम्प्रतम्। श्रीसूत उवाच। दिव्यसिंहासनासीनं सर्वदेवैरभिष्टुतम् साष्टाङ्गं प्रणिपत्यैनं ब्रह्माणं भुवनेश्वरम्। नारदः परिपप्रच्छ कृताञ्जलिरुपस्थितः। नारद उवाच। लोकनाथसुरश्रेष्ठ सर्वज्ञकरुणाकर षण्मुखस्य परं स्तोत्रं पावनं पापनाशनम्। हे धातः पुत्रवात्सल्या तद्वदः प्रणताय मे। उपदिश्यतु मामेवं रक्ष रक्ष कृपानिधे। ब्रह्मोवाच। शृणु वक्ष्यामि देवर्षे स्तवराजमिदं परम्। मातृकामालिकायुक्तं ज्ञानमोक्षसुखप्रदम्। सहस्राणि च नामानि षण्मुखस्य महात्मनः। यानि नामानि दिव्यानि दुःखरोगहराणि च तानि नामानि वक्ष्यामि कृपया त्वयि नारद। जपमात्रेण सिद्ध्यन्ति मनसा चिन्तितान्यपि। इहामुत्र परं भोगं लभते नात्र संशयः। इदं स्तोत्रं परं पुण्यं कोटियज्ञफलप्रदम्। सन्देहो नात्र कर्तव्यः शृणु मे निश्चितं वचः। ॐ अस्य श्रीसुब्रह्मण्यसहस्रनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः, अनुष्टुप् छन्दः, सुब्रह्मण्यो देवता, शरजन्माक्षय इति बीजं, शक्तिधरोऽक्षयकार्तिकेय इति शक्तिः, क्रौञ्चधर इति कीलकं, शिखिवाहन इति कवचं, षण्मुखाय इति ध्यानं। श्रीसुब्रह्मण्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ शं ओङ्कारस्वरूपाय ओजोधराय ओजस्विने सुहृदाय हृष्टचित्तात्मने भास्वररूपाय अङ्गुष्ठाभ्यां नमः। ॐ रं षट्कोणमध्यनिलयाय षट्किरीटधराय श्रीमते षडाधाराय तर्जनीभ्यां नमः। ॐ वं षण्मुखाय शरजन्मने शुभलक्षणाय शिखिवाहनाय मध्यमाभ्यां नमः। ॐ नं कृशानुसम्भवाय कवचिने कुक्कुटध्वजाय अनामिकाभ्यां नमः। ॐ भं कन्दर्पकोटिदीप्यमानाय द्विषट्भागवे द्वादशाक्षाय कनिष्ठिकाभ्यां नमः। ॐ बं खेटधराय खड्गिने शक्ति अस्ताय करदलकरपृष्ठाभ्यां नमः। ॐ शं ओङ्कारस्वरूपाय ओजोधराय ओजस्विने सुहृदाय हृष्टचित्तात्मने भास्वररूपाय हृदयाय नमः। ॐ रं षट्कोणमध्यनिलयाय षट्किरीटधराय श्रीमते षडाधाराय शिरसे स्वाहा। ॐ वं षण्मुखाय शरजन्मने शुभलक्षणाय शिखिवाहनाय शिखायै वषट्। ॐ नं कृशानुसम्भवाय कवचिने कुक्कुटध्वजाय कवचाय हुम्। ॐ भं कन्दर्पकोटिदीप्यमानाय द्विषट्भागवे द्वादशाक्षाय नेत्रत्रयाय वौषट्। ॐ वं खेटधराय खड्गिने शक्ति अस्ताय अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। ध्यायेत् षण्मुखमिन्दुकोटिसदृशं रत्नप्रभाशोभितम्। भालार्कद्युतिषट्किरीटविलसत्केयूरहारान्वितं कर्णालम्बितकुण्डलप्रविलसद्घण्टस्थलाशोभितं काञ्चीकङ्कणकिङ्किरीरवयुतं शृङ्गारसारोदयं ध्यायेदीप्सितसिद्धितं शिवसुतं श्रीद्वादशाक्षं गुहं केटं कुक्कुटमङ्कुशं च वरदं पाशं धनुश्चक्रकं वज्रं शक्तिमसिं च शूलमभयं दोर्भिर्धृतं षण्मुखं देवं चित्रमयूरवागणगतं चित्राम्बरालङ्कृतम् अचिन्त्यशक्तिरणकस्त्वक्षोभ्यस्त्वत्पराजितः अनाथवत्सलो मोघस्त्वच्छोकोऽप्यजरो भयः अत्युधारोह्यगहरस्त्वदग्रण्यो द्विजाग्रतः त्वदग्रण्यो द्विजासुतः अनन्तमहिमापारोऽनन्तसौख्यप्रदो व्ययः अनन्तमोक्षधोनादिः अप्रमेयोऽक्षरोच्युतः अकल्मषोऽभिरामोऽग्रधुर्यश्चामितविक्रमः अनाथनाथो ह्यमलो ह्यप्रमत्तोऽमरप्रभुः अरिन्दमोऽखिलाधारस्त्वणिमादिगुणोऽग्रणीः अग्निपूरणवद्याङ्गो ह्यद्भुतोऽभिष्टदायकः अतीन्द्रियोऽप्रमेयात्मा ह्यदृश्योऽव्यक्तलक्षणः आपद्विनाशकस्त्वार्य आड्य आगमसंस्तुतः आर्तसंरक्षणस्त्वाद्य आनन्दस्त्वार्यसेवितः आश्रितेष्टार्थवरद आनन्द्यार्थफलप्रदः आश्चर्यरूप आनन्द आपन्नार्तिविनाशनः इभवक्त्रानुजस्तुष्ट इभासुरहरात्मजः इतिहासश्रुतिस्तुत्य इन्द्रभोगफलप्रदः इष्टापूर्तफलप्राप्तिः इष्टेष्टवरदायकः इहामुत्रेष्टफलद इष्टदस्त्विन्द्रवन्दितः ईडनीयस्त्वशीपुत्र ईप्सितार्थप्रदायकः ईति भीतिहरश्चेड्य ईषणात्रयवर्जितः उदारकीर्तिरुद्योगी चोत्कृष्टोरुपराक्रमः उत्कृष्टशक्तिरुत्साग उदारश्चोत्सवप्रियः उज्जृम्भ उद्भवश्चोग्र उदग्रश्चोग्रलोचनः उन्मत्त उग्रशमन उद्वेगनोग्नरेश्वरः उरुप्रभावचोदीर्ण उमापुत्र उदारदीः ऊर्ध्वरेतस्सुतस्तूर्ध्व गदितस्तूर्ध्वपालकः ऊर्जितस्तूर्ध्वगस्तूर्ध्व ऊर्ध्वलोकैकनायकः ऊर्जावानूर्जितोद्धार ऊर्जितोर्जितशासनः ऊर्जितोर्जितशासनः ऋषिदेवगणस्तुत्य ऋणत्रयविमोचनः ऋजुरूपोह्यजुकर ऋजुर्मार्गप्रदर्शनः ऋतम्भरोह्यधृप्रीत ऋषभस्त्वद्धितस्तुतः लुलितोद्धारकोलूत भवपाशप्रभञ्जनः येनाङ्गदरसत्पुत्र एक येनो विनाशनः ऐश्वर्यदश्चैन्द्रभोगी चैतिहश्चैन्द्रवन्दितः ओजस्वीचौषधिस्थान ओजोदश्चौदनप्रदः औदार्यशील औमेय औग्र औन्नत्तदायकः औदार्य औषधकर औषधं चौषधाकरः अंशुमानंशुमालीड्य अम्बिकातनयोन्नतः अन्धकारिसुतोऽन्धत्व आरिचाम्बुजलोचनः अस्तमायोमराधीशो ह्यस्पष्टोत्तोकपुण्यतः अस्तामित्रोऽस्तरूपश्चात्लत्सुगतिदायकः कार्तिकेयः कामरूपः कुमारः क्रौञ्चदारणः कामदः कारणं काम्यः कमनीयः कृपाकरः काञ्चनाभः कान्तियुक्तः कामी कामप्रदः कविः कीर्तिकृत्कुक्कुटधरः कूटस्थः कुवलेक्षणः कुङ्कुमाङ्गः क्लमहरः कुशलः कुक्कुटध्वजः कुशानुसम्भवः क्रूरः क्रूरघ्नः कलितापकृत् कामरूपः कल्पतरुः कान्तः कामितदायकः कल्याणकृत्क्लेशनाशः कृपालु करुणाकरः कलुशग्नक्रियाशक्तिः कठोरः कवचीकृति कोमलाङ्गः कुशप्रीतः कुत्सितघ्नः कलाधरः ख्यातः केटधरः खड्गी कट्वाङ्गी कलनिग्रहः ख्यातिप्रदः केचरेशः ख्यातेः केचरस्तुतः खरतापकरस्वस्थः केचरः केचराश्रयः खण्डेन्दुमौलितनयः केलः केचरपालकः। कस्तलः खण्डितार्कश्च केचरी जनपूजितः। गाङ्गेयो गिरिजापुत्रो गणनाथानुजो गुहः। कोप्ता गीर्वाणसंसेव्यो गुणातीतो गुहाश्रयः। गतिप्रदो गुणनिधिः गम्भीरो गिरिजात्मजः। गूढरूपो गदहरो गुणाधीशो गुणाग्रणीः। गोधरो गहनो गुप्तो गर्वज्ञो गुणवर्धनः। गुह्यो गुणज्ञो गीतिज्ञो गतातङ्गो गुणाश्रयः। गद्यपद्यप्रियो पुण्यो गोस्तुतो गगणेचरः। गणनीयचरित्रश्च गतक्लेशो गुणार्णवः। गूर्णिताक्षो गृणिनिधिः गणगम्भीरघोषणः। घण्टानादप्रियो घोषो घोराघौघविनाशनः। घनानन्दो घर्महन्ता घृणावान् घृष्टिपादकः। घृणी घृणाकरो घोरो घोरदैत्यप्रहारकः। घटितैश्वर्यसन्दोहो गणार्थो गणसङ्क्रमः। चित्रकृच्चित्रवर्णश्च चञ्चलश्च फलद्युतिः। चिन्मयश्चित्स्वरूपश्च चिरानन्दश्चिरन्तनः। चित्रकेलिश्चित्रतरः चिन्तनीयश्चमत्कृतिः। चोरग्नश्चतुरश्चारु चामीकरविभूषणः। चन्द्रार्ककोटिसदृशश्चन्द्रमौलितनुभवः। छादिताङ्गश्छद्महन्ता छेदिता किल पातकः। छेदीकृततमक्लेशश्छत्रीकृतमगायशाः। छादिताशेषसन्तापश्चुरितामृतसागरः। छन्नस्त्रैगुण्यरूपश्च चादेहश्छिन्नसंशयः। छन्दोमयश्छन्दगामी छिन्नपाशश्च विच्छदः। जगज्जितो जगत्पूज्यो जगज्ज्येष्ठो जगन्मयः। जनको जाह्नवी सूनुगो जितामित्रो जगद्गुरुगो। जयी जितेन्द्रियो जैत्रो जरामरणवर्जितः। ज्योतिर्मयो जगन्नाथो जगज्जीवो जनाश्रयः। जगत्सेव्यो जगत्कर्ता जगत्साक्षी जगत्प्रियः। जम्बारिवन्द्यो जयदो जगज्जन्म मनोहरः। जगदानन्दजनको जनजाड्यापहारकः। जपाकुसुमसङ्काशो जनलोचनशोभनः। जनेश्वरो जितक्रोधो जनजन्मनिबर्हणः। जयदो जन्तुतापघ्नो जितजैत्यमगाव्रजः। जितमायो जितक्रोधो जितसङ्गो जनप्रियः। जञ्झानिलमगावेगो जरिताशेषपातकः। जर्जरीकृतदैत्यौघो जल्लरीवाद्यसम्प्रियः। ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमगानिधिः। टङ्कारनृत्तविभवः टङ्कवज्रध्वजाङ्कितः। टङ्किताखिललोकश्च टङ्कितैनस्तमोरविः। डम्बरप्रभवो डम्बो डम्बो डमरुकप्रियः। डमरोत्कटसन्नादो डिम्बरूपस्वरूपकः। डक्कानादप्रीतिकरो ढालितासुरसङ्कुलः। डौकितामरसन्दोगो डुण्डिविघ्नेश्वरानुजः। तत्त्वज्ञस्तत्त्वगस्तीव्रस्तपोरूपस्तपोमयः। त्रयीमयस्त्रिकालज्ञस्त्रिमूर्तिस्त्रिगुणात्मकः। त्रिदशेषस्तारकारिये तापज्ञस्तापसप्रियः। तुष्टिदस्तुष्टिकृत्तीक्ष्णस्तपोरूपस्त्रिकालवित्। स्तोतास्तव्यस्तव प्रीतः स्तुतिस्तोत्रं स्तुतिप्रियः। स्थितः सायी स्थापकश्च स्थूलसूक्ष्मप्रदर्शकः। स्तविष्टस्तविरस्थूलः स्थानदस्थैर्यदस्थिरः। दान्तो दयापरो धाता दुरितघ्नो दुरासदः। दर्शनीयो दयासारो देवदेवो दयानिधिः। धुराधर्षो दुर्विगाह्यो दक्षो दर्पणशोभितः। दुर्धरो दानशीलश्च द्वादशाक्षो द्विषड्भुजः। द्विषट्कर्णो द्विषड्बाहुगो दीनसन्तापनाशनः। दन्तशूकेश्वरो देवो दिव्यो दिव्याकृतिर्दमः। दीर्घवृत्तो दीर्घबाहुगो दीर्घदृष्टिर्दिवस्पतिः। दण्डो दमयिता दर्पो देवसिंहो दृढव्रतः। दुर्लभो दुर्गमो दीप्तो दुष्प्रेष्यो दिव्यमण्डनः। दुरादुरग्नो दुःखग्नो दुरारिग्नो दिशाम्पतिः। दुर्जयो देवसेनेशो दुर्ज्ञेयो दुरतिक्रमः। दम्भो दृप्तश्च देवर्षिः दैवज्ञो दैवचिन्तकः। धुरन्धरो धर्मपरो धनदो धृतिवर्तनः। धर्मेशो धर्मशास्त्रज्ञो धन्वी धर्मपरायणः। धनाध्यक्षो धनपतिः धृतिमान् धूतकिल्बिषः। धर्महेतुर्धर्मशूरो धर्मकृद्धर्मविध्रुवः। धाता धीमान् धर्मचारी धन्यो धुर्यो धृतव्रतः। नित्योत्सवो नित्यतृप्तो निर्लेपो निश्चलात्मकः। निरवद्यो निराधारो निष्कलङ्को निरञ्जनः। निर्ममो निरहङ्कारो निर्मोघो निरुपद्रवः। नित्यानन्दो निरातङ्गो निष्प्रपञ्चो निरामयः। निरवद्यो निरीहश्च निर्दर्शो निर्मलात्मकः। नित्यानन्दो निर्जरेशो निस्सङ्गो निगमस्तुतः। निष्कण्टको निरालम्बो निष्प्रत्योगो निरुद्भवः। नित्यो नियतकल्याणो निर्विकल्पो निराश्रयः। नेता निधर्णैकरूपो निराकारो नधीसुतः। पुलिन्दकन्यारमणः पुरुजित्मप्रियः। प्रत्यक्षमूर्तिः प्रत्यक्षः परेशः पूर्णपुण्यदः। पुण्याकरः पुण्यरूपः पुण्यः पुण्यपरायणः। पुण्योदयः परं ज्योतिः पुण्यकृत्पुण्यवर्धनः। परानन्दः परतरः पुण्यकीर्तिः पुरातनः। प्रसन्नरूपः प्राणेशः पन्नगः पापनाशनः। प्रणतार्तिहरः पूर्णः पार्वतीनन्दनः प्रभुः। भूतात्मा पुरुषः प्राणः प्रभवः पुरुषोत्तमः। प्रसन्नः परमस्पष्टः परः परिमृडः परः। परमात्मा परब्रह्मा परार्थप्रियदर्शनः। पवित्रः पुष्टिदः पूर्तिः पिङ्गलः पुष्टिवर्धनः। पापहारी पाशधरः प्रमत्तासुरशिक्षकः। पावनः पावकः पूज्यः पूर्णानन्दः परात्परः। पुष्कलः प्रवरः पूर्वः पितृभक्तः पुरोगमः। प्राणदः प्राणिजनकः प्रतिष्ठः पावकोद्भवः। परब्रह्मस्वरूपश्च परमैश्वर्यकारणो। परर्धितः पुष्टिकरः प्रकाशात्मा प्रतापवान्। प्रज्ञापरप्रकृष्टार्थः पृथुः पृथुपराक्रमः। फणीश्वरः फणिवरः फणामणिविभूषणः। फलदः फलहस्तश्च पुल्लाम्बुजविलोचनः। पटुच्चाटिपपापौघः फणिलोकविभूषणः। बागुलेयो बृहद्रूपो बलिष्ठो बलवान् बली। ब्रह्मेश विष्णुरूपश्च बुद्धो बुद्धिमताम्बरः। बालरूपो ब्रह्मगर्भो ब्रह्मचारी बुधप्रियः। बहुश्रुतो बहुमतो ब्रह्मण्यो ब्राह्मणप्रियः। बलप्रमथनो ब्रह्मा बहुरूपो बहुप्रदः। बृहद्भानुतनुद्भूतो बृहत्सेनो बिलेशयः। बहुबाहुर्बलः श्रीमान् बहुदैत्यविनाशकः। बिलद्वारान्तरालस्थो बृहच्छक्तिर्धनुर्धरः। बालार्कद्युतिमान् बालो बृहद्भक्षा बृहद्धनुः। भव्यो भोगीश्वरो भाव्यो भवनाशो भवप्रियः। भक्तिगम्यो भयकरो भावज्ञो भक्तसुप्रियः। भुक्तिमुक्तिप्रदो भोगी भगवान् भाग्यवर्धनः। भ्राजिष्णुर्भावनो भर्ता भीमो भीमपराक्रमः। भूतिदो भूतिकृद्भोक्ता भूतात्मा भुवनेश्वरः। भावको भीकरो भीष्मो भावकेष्टो भवोद्भवः। भवतापप्रशमनो भोगवान् भूतभावनः। भोज्यप्रदो भ्रान्तिनाशो भानुमान् भुवनाश्रयः। भूरिभोगप्रदो भद्रो भजनीयो भिषग्वरः। मगासेनो मगोद्धारो महाशक्तिर्मगाद्युतिः। मगाबुद्धिर्मगावीर्यो महोत्साहो मगाबलगा। महाभोगी मगामायी मेधावी मेखली मगान्। मुनिस्तुतो मगामान्यो महानन्दो महायशाः। महोर्जितो माननिधिः मनोरथफलप्रदः। मगोदयो मगापुण्यो महाबलपराक्रमः। मानदो मदितो माली मुक्तामाला विभूषणः। मनोहरो महामुख्यो मगर्धिर्मूर्तिमान् मुनिः। मगोत्तमो मगोपायो मोक्षदो मङ्गलप्रदः। मुदाकरो मुक्तिदाता महाभोगो महोरगः। यशस्करो योगयोनिः योगिष्ठो यमिनाम्बरः। यशस्वी योगपुरुषो योग्यो योगनिधिर्यमी। यदि सेव्यो योगयुक्तो योगविद्योगसिद्धिदः। यन्त्रो यन्त्री च यन्त्रज्ञो यन्त्रवाहकः। यातनारहितो योगी योगीशो योगिनाम्बरः। रमणीयो रम्यरूपो रसज्ञो रसभावनः। रञ्जनो रञ्जितो रागी रुचिरो रुद्रसम्भवः। रणप्रियो रणोधारो रागद्वेषविनाशनः। रत्नार्ची रुचिरो रम्यो रूपलावण्यविग्रहः। रत्नाङ्गदधरो रत्नभूषणो रमणीयकः। रुचिकृत् रोचमानश्च रञ्जितो रोगनाशनः। राजीवाक्षो राजराजो रक्तमाल्यानुलेपनः। राजद्वेदागमस्तुत्यो रजःसत्त्वगुणान्वितः। रजनीशकलारम्यो रत्नकुण्डलमण्डितः। रत्नसन्मौलिशोभाढ्यो रणन्मञ्जीरभूषणः। लोकैकनाथो लोकेशो ललितो लोकनायकः। लोकरक्षो लोकशिक्षो लोकलोचनरञ्जितः। लोकबन्धुर्लोकधाता लोकत्रयमहाहितः। लोकचूडामणिर्लोकवन्द्यो लावण्यविग्रहः। लोकाध्यक्षस्तु लीलावान् लोकोत्तरगुणान्वितः। वरिष्ठो वरदो वैद्यो विशिष्टो विक्रमो विभुः। विबुधाग्रचरो वश्यो विकल्पपरिवर्जितः। पिपाशो विगतातङ्गो विचित्राङ्गो विलोचनः। विद्याधरो विशुद्धात्मा वेदाङ्गो विबुधप्रियः। वचस्करो व्यापकश्च विज्ञानी विनयान्वितः। विद्वत्तमो विरोधिघ्नो वीरो विगतराघवान्। वीतभावो विनीतात्मा वेदगर्भो वसुप्रदः। विश्वदीप्तिर्विशालाक्षो विजितात्मा विभावनः। वेदवेद्यो विधेयात्मा वीतदोषश्च वेदवित्। विश्वकर्मा वीतभयो वागीशो वासवार्जितः। वीरध्वंसो विश्वमूर्तिः विश्वरूपो वरासनः। विशाखो विमलो वाग्मी विद्वान् वेदधरो वटुः। वीरचूडामणिर्वीरो विद्येशो विबुधाश्रयः। विजयी विनयी वेत्ता वरीयान् विरजा वसुः। वीरग्नो विज्वरो वेद्यो वेगवान् वीर्यवान् वशी। वरशीलो वरगुणो विशोको वज्रधारकः। शरजन्मा शक्तिधरः शत्रुघ्नः शिखिवाहनः। श्रीमान् सृष्टः शुचिः शुद्धः शाश्वतः श्रुतिसागरः। शरण्यः सुभदः शर्म शिष्टेष्टः शुभलक्षणः। शान्तः शूलधरः श्रेष्ठः शुद्धात्मा शङ्करः शिवः। शितिकण्ठात्मजः शूरः शान्तिदः श्लोकनाशनः। षाण्मातुरः षण्मुखश्च षड्गुणैश्वर्यसंयुतः। षट्चक्रस्थः षडूर्मिघ्नः षडङ्गश्रुतिपारकः। षड्भावरहितः षट्कः षट्ठास्तस्मृतिपारकः। षड्वर्गदाता षड्ग्रीवः षडरिघ्नः षटाश्रयः। षट्किरीटधरः श्रीमान् षडाधारश्च षट्क्रमः। षट्कोणमध्यनिलयः षण्डत्वपरिहारकः। सेनानी सुभगस्कन्दः सुरानन्दः सतां गतिः। सुब्रह्मण्यः सुराध्यक्षः सर्वज्ञः सर्वतः सुखी। सुलभः सिद्धिदः सौम्यः सिद्धेशः सिद्धिसाधनः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धसाधु सुरेश्वरः। सुभुजः सर्वदृक्साक्षी सुप्रसादः सनातनः। सुधापतिः स्वयं ज्योतिः स्वयंभुः सर्वतोमुखः। समर्थः सत्कृतिः सूक्ष्मः सुघोषः सुखदः सुकृत्। सुप्रसन्नः सुरश्रेष्ठः सुशीलः सत्यसाधकः। सम्भाव्यः सुमनः सेव्यः सकलागमपारगः। सुव्यक्तः सच्चिदानन्दः सुवीरः सुजनाश्रयः। सर्वलक्षणसम्पन्नः सत्यधर्मपरायणः। सर्वदेवमयः सत्यः सदा मृष्टान्नदायकः। सुधापी सुमतिः सत्यः सर्वविघ्नविनाशनः। सर्वदुःखप्रशमनः सुकुमारः सुलोचनः। सुग्रीवः सुधृतिः सारः सुराराध्यः सुविक्रमः। सुरारिघ्नः स्वर्णवर्णः सर्पराजः सदाशुचिः। सप्तार्चिर्भूसुरवरः सर्वायुधविशारदः। हस्तिचर्माम्बरसुतो अस्तिवागणसेवितः। हस्तचित्रायुधधरो हृतागो असिताननः। हेमभूषो अरिद्वर्णो हृष्टिदो वृष्टिवर्धनः। हेमाद्रिविध्वंसरूपो हुङ्कारहतकिल्बिषः। हिमाद्रिजातातनुजो अरिकेशो हिरण्मयः। हृद्यो हृष्टो अरिसको हंसो हंसगतिरविः। हिरण्यवर्णो इतकृते दर्शदो हेमभूषणः। हरप्रियो इतकरो हतपापो अरोद्भवः। क्षेमदः क्षेमकृत्क्षेम्यः क्षेत्रज्ञक्षामवर्जितः। क्षेत्रपालक्षमाधारः क्षेमक्षेत्रक्षमाकरः। क्षुदग्नक्षान्तिदक्षेमः क्षितिभूषक्षमाश्रयः। क्षान्तिदागक्षितिधरः क्षीणसंरक्षणक्षमः। क्षणभङ्गुरसन्नद्धगणशोभितपर्दकः। क्षितिभिन्नादतनया मुखपङ्कजभास्करः। क्षतायितक्षरशान्ता क्षन्ता क्षतदोषक्षमाणितिः। क्षपिता किल सन्तापः क्षपाणातः समाननः। ॐ शं ओङ्कारस्वरूपाय ओजोदराय ओजस्विने सुहृदाय हृष्टचित्तात्मने भास्वररूपाय अङ्गुष्ठाभ्यां नमः। ॐ रं षट्कोणमध्यनिलयाय षट्किरीटधराय श्रीमदे षडाधाराय तर्जनीभ्यां नमः। ॐ वं षण्मुखाय शरजन्मणे शुभलक्षणाय शिखिवागणाय मध्यमाभ्यां नमः। ॐ नं कृशानुसम्भवाय कवचिने कुक्कुटध्वजाय अनामिकाभ्यां नमः। ॐ बं गन्धर्वकोटिदीप्यमानाय द्विषट्भागवे द्वादशाक्षाय कनिष्ठिकाभ्यां नमः। ॐ वं खेटधराय खड्गिने शक्ति अस्ताय करदलकरपृष्ठाभ्यां नमः। ॐ शं ओङ्कारस्वरूपाय ओजोदराय ओजस्विने सुहृदाय हृष्टचित्तात्मने भास्वररूपाय हृदयाय नमः। ॐ रं षट्कोणमध्यनिलयाय षट्किरीटधराय श्रीमदे षडाधाराय शिरसे स्वाहा। ॐ वं षण्मुखाय शरजन्मणे शुभलक्षणाय शिखिवागणाय शिखायै वषट्। ॐ नं कृशानुसम्भवाय कवचिने कुक्कुटध्वजाय कवचाय हुम्। ॐ भं गन्धर्वकोटिदीप्यमानाय द्विषट्भागवे द्वादशाक्षाय नेत्रत्रयाय वौषट्। ॐ वं केटधराय खड्गिने शक्ति अस्ताय अस्त्राय पट्। भूर्भुवः सुवरोमिति दिग्विमोघः। इति नाम्नां सहस्राणि षण्मुखस्य च नारद। यत्पठेत् शृणुयाद्वापि भक्तियुक्तेन चेतसा ससद्यो मुच्यते पापै मनोवाक्काय सम्भवैः। आयुर्वृद्धिकरं पुंसां स्थैर्यवीर्यविवर्धनं वाक्येनैकेन वक्ष्यामि वाञ्छितार्थं प्रयच्छति। तस्मात् सर्वात्मना ब्रह्मन्नियमेन जपेत् सुधीः। इति स्कन्दपुराणे ईश्वरप्रोक्ते ब्रह्मणारदसंवादे श्रीसुब्रह्मण्यसहस्रनामस्तोत्रं।